हिरण्यवर्णां हरिणीं सुवर्णरजदक्षजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां महावह जातवेदो लक्ष्मीं मनपहामिनी यस्यां हिरण्यं विन्देयं कामस्त्वं पुरुषानहम् अश्वपूर्वां रथमद्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वहे शीर्मा देवी तुषताम् कांशोऽश्वितां हिरण्यप्ताहारामार्त्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पत्ने स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासामृषाज्वलन्तीं त्रियं लोके देवजुष्टावतारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनश्च तां त्वां वृणे आदित्यवर्णे तपसो दिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च भाग्या लक्ष्मीः उभयिदम्